अथ 16 सर्गः। तामेवम् ब्रुवतीम् ताराम् ताराधिपनिभाननाम् वाली निर्भर्त्सयामास वचनम् चेदमब्रवीत्। गर्जतोऽस्य सुसंरब्धम् भ्रातुः शत्रोर्विशेषतः मर्शयिष्यामि केनापि कारणेन वरानने। अधर्षितानाम् शूराणाम् समरेष्वनिवर्तिनाम् धर्षणामर्षणम् भीरुमरणादतिरिच्यते। सोढुम् न च समर्थोऽहम् युद्धकामस्य संयुगे सुग्रीवस्य च संरम्भम् हीनग्रीवस्य गर्जितम् न च कार्यो विषादस्ते राघवम् प्रतिमत्कृते। धर्मज्ञश्च कृतज्ञश्च कथम् पापम् करिष्यति निवर्तस्व सहस्त्रीभिः कथम् भूयोऽनुगच्छसि। सौहृदम् दर्शितम् तावन्मयि भक्तिस्त्वया कृता प्रतियोत्स्याम्यहम् गत्वा सुग्रीवम् जहि सम्भ्रमम्। दर्पम् चास्य विनेष्यामि न च प्राणैर्वियोक्ष्यते। अहम् ह्याजिस्थितस्यास्य करिष्यामि यदीप्सितम्। वृक्षैर्मुष्टिप्रहारैश्च पीडितः प्रतियास्यति न मे गर्वितमायस्तम् सहिष्यति दुरात्मवान्। कृतम् तारे सहायत्वम् दर्शितम् सौहृदम् मयि शापितासि मम प्राणैर्निवर्तस्व जनेन च। अलम् जित्वा निवर्तिष्येतमहम् भ्रातरम् रणे। तम् तु तारा परिष्वज्य वालिनम् प्रियवादिनी चकार रुदती मन्दम् दक्षिणा सा प्रदक्षिणम्। ततः स्वस्त्ययनम् कृत्वा मन्त्रविद्विजयैषिणी अन्तःपुरम् सहस्रेभिः प्रविष्टा शोकमोहिता। प्रविष्टायाम् तु तारायाम् सहस्रेभिः स्वमालयम् नगर्या निर्ययौ क्रुद्धो महासर्प इव श्वसन्। स निःश्वस्य महारोषो वाली परमवेगवान् सर्वतश्चारयन् दृष्ट्यम् शत्रुदर्शनकाङ्क्षया। सददर्श ततः श्रीमान् सुग्रीवम् हेमपिङ्गलम् सुसंवीतमवष्टब्धम् दीप्यमानमिवानलम्। तम् स दृष्ट्वा महाबाहुः सुग्रीवम् पर्यवस्थितम् गाढम् परिदधे वासो वाली परमकोपनः। स वाली गाढसंवीतो मुष्टिमुद्यम्य वीर्यवान् सुग्रीवमेवाभिमुखो ययौ योद्धुम् कृतक्षणः। श्लिष्टम् मुष्टिम् समुद्यम्य संरब्धतरमागतः सुग्रीवोऽपि समुद्दिश्य वालिनम् हेममालिनम्। तम् वाली क्रोधताम् राक्षः सुग्रीवम् रणकोविदम् आपतन्तम् महावेगमिदम् वचनमब्रवीत्। एष मुष्टिर्महान् बद्धो गाढः सुनियताङ्गुलिः मया वेगविमुक्तस्ते प्राणानादाय यास्यति। एवमुक्तस्तु सुग्रीवः क्रुद्धो वालिनमब्रवीत् तव चैष हरन् प्राणान् मुष्टिः पततु मूर्धनि। ताडितस्तेन तम् क्रुद्धः समभिक्रम्य वेगतः अभवच्छोणितोद्गारी सा पीड इव पर्वतः। सुग्रीवेण तु निःशङ्कम् सालमुत्पाट्य तेजसा गात्रेष्वभिहतो वाली वज्रेणेव महागिरिः। स तु वृक्षेण निर्भग्नः सालताडनविह्वलः गुरुभारभराक्रान्तानौ ससार्थेव सागरे। तौ भीमबलविक्रान्तौ सुपर्णसमवेगितौ प्रवृद्धौ घोरवपुषौ चन्द्रसूर्याविवाम्बरे। परस्परममित्रघ्नौ छिद्रान्वेषणतत्परौ ततो वर्धत वाली तु बलवीर्यसमन्वितः। सूर्यपुत्रो महावीर्यः सुग्रीवः परिहीयत वालिना भग्नदर्पस्तु सुग्रीवो मन्दविक्रमः। वालिनम् प्रति सामर्शो दर्शयामास राघवम् वृक्षैः सशाखैः शिखरैर्वज्रकोटिनिभैर्नखैः मुष्टिभिर्जानुभिः पद्भिर्बाहुभिश्च पुनः पुनः। तयोर्युद्धमभूद्घोरम् वृत्रवासवयोरिव तौ शोणिताक्तौ युध्येताम् वानरौ वनचारिणौ मेघाविव महाशब्दैस्तर्जमानौ परस्परम्। हीयमानमथा पश्यत् सुग्रीवम् वानरेश्वरम् प्रेक्षमाणम् दिशश्चैव राघवः स मुहुर्मुहुः। ततो रामो महातेजा आर्तम् दृष्ट्वा हरीश्वरम्
सशरम् वीक्षते वीरो वालिनो वधकाङ्क्षया ततो धनुषि सन्धाय शरमाशीविषोपमम् पूरयामास तच्चापम् कालचक्रमिवान्तकः तस्य ज्यातलघोषेण त्रस्ताः पत्ररथेश्वराः प्रदुद्रुवुर्मृगाश्चैव युगान्त इव मोहिताः मुक्तस्तु वज्रनिर्घोषः प्रदीप्ताशनिसन्निभः राघवेण महाबाणो वालिवक्षसि पातितः ततस्तेन महातेजा वीर्ययुक्तः कपीश्वरः वेगेनाभिहतो वाली निपपातमहीतले इन्द्रध्वज इवोद्धूतः पौर्णमास्याम् महीतले आश्वयुक्समये मासि गतः श्रीको विचेतनः बाष्पसमृद्धकण्ठस्तु वाली चार्तस्वरः शनैः नरोत्तमः कालयुगान्तकोपमम् शरोत्तमम् काञ्चनरूप्यभूषितम् ससर्जदीप्तम् तममित्रमर्दनम् सधूममग्निम् मुखतो यथा हरः अथोक्षितः शोणिततोयविस्रवैः सुपुष्पिताशोक इवानिलोद्धतः विचेतनो वासवसूनुराहवे प्रभ्रंशितेन्द्रध्वजवत्क्षितिम् गतः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 16 सर्गः।